स्वस्ति श्री गणेशाय नमः। ओम नमः शिवाय। श्री पुष्पदंत उवाच, महिम्नः पारं ते परम विदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तद्वसन्नास्त्वयि गिरः। अथावाच्यः सर्वः स्वमति परिणामावधिगृणन् ममापेश स्तोत्रे हर निरपवादः परिकरः। अतीतः पन्थानं तव च महिमा वाङ्मनसयो तद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि। सकस्य स्तोताभ्यः कतिविधगुणः कस्य विषयः। पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्पेता वाचः परममृतं निर्मितवत। स्तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम्। मम त्वेतां वाणी गुणकथन पुण्येन भवतः। पुनामित्यर्थेऽस्मिन् पुरमथन बोधिर्व्यवसिता। तवेश्वर्यं यत् जगदुदय रक्षा प्रलयकृत्। त्रयी वस्तुभ्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरद रमणीयामरमणिम्। विहन्तुं व्याक्रोशिं द्विदधत इहैके जडधियः। किमिह किं कायः स खलु किमुपाय त्रिभुवनम्। किमाधारो धाता सृजति किमुपादान इति च। अत कैर्श्वर्ये त्वयि यनवसरदोस्तो हत धियः। कुतर्कोऽयं काचिन्मुखरयति मोहाय जगतः। अजन्मानो लोकः किमवयवन्तोऽपि जगता। मधेष्ठातारं किं भवविधिर्नादृत्य भवति। अनीशो वा कुर्याद्भुवनजनने कः परिकरो। यतो मन्दास्त्वा प्रत्यमरवरशंसेरत इमे। त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति। प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च। रुचीनां वैचित्र्याद्रिजुकुटिलनापथजुषाम्। नृणामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्ष खड्वाङ्गं परशुरजिनं भस्मपणिनः। कपालं चेति यत्तव वरदतन्त्रोपकरणम्। सुरास्तां तां हृदिं दधति तु भवद्भ्रूप्रणीताम्। न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदम्। परो द्रोव्याद्रोव्ये जगति गदतेऽप्यस्तविषये। समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव। स्तुवन् जिह्णेमि त्वां न खलु ननु दृष्टा मृक्मुखरता। तवेश्वर्यं यत्नाद्यदुपरि विरञ्चिर्हरिरदः। परेच्छेतुं यात वनलमिनलस्कन्धवपुषः। ततो भक्ते श्रद्धा भरगुरुगृणद्भ्यां गिरिशय। स्वयं तस्ते ताभ्यां तव किमनुवृत्तिर्न फलति।
अयत्नादा साध्य त्रिभुवनम वैरभ्यतिकरम् दशास्यो यद्बाहून भृतरण कण्डूपरवशान् शिरः पद्मक्षीणीरचित चरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते स्त्रिपुरहरवे स्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगत सारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयत अलभ्यापातालेऽप्यलसचलिताङ्गोष्ठशिरसि प्रतिष्ठा त्वय्यासे ध्रुवमुपचितो मुह्यति खल यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सति अधश्चक्रे बाणः परिजनविधेय त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसि तरि त्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनति अकाण्ड ब्रह्माण्ड क्षयचकित देवासुरकृपा विधेयस्यासीद्य स्त्रीनयन विशंसं हृतवतः सकल्माषः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गाभ्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखाः स पश्य निषत्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वशेषुपत्य परिभुव महीपादाघाताद्व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्यद्भुजपरिगरोग्णग्रहणम् मुहूर्त्योर्द्योस्त्यं यात्यनिभृतजटा ताडितटता जगद्रक्षायै त्वं नटसि ननु वामेव विभुता वियद्व्यापि तारागणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्य प्रेषतलघुदृष्टशिरसि ते जगद्वीपाकारं जलदिवलयं तेन कृतमित्यनेनैवो नेयं धृतमहिमदिव्यं तव वपुः रथक्षोणीयन्ता शतधृतिरगेन्द्रोधनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणीशर इति दिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधि विधैर्यैः क्रीडन्त्यो न खलु परतन्त्राः प्रभुदिय हरेस्ते साहस्रं कमलबलिमाधयपदयोः यदेको ने तस्मिन् निजमुदहरन्नेत्रकमलम् गतो भक्त्योद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अत स्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्म सुजनः क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृता ऋषीणामार्वेज्यं शरणद सदस्या सुरगणाः
क्रतुर्भ्रंशस्त्वत्तः क्रतुफलवेदानभ्यसनेन ध्रुवं करतु श्रद्धा विदुरमविचाराय हिमकः प्रजानाथं नाथ प्रसवमभिकं स्वां दुहितरं गतं रोहितभूतामृरमयिषु मृष्यस्य वपुषा धनुष्पाणेर्यार्तं देवमपि सपत्रा कृतममुं प्रसन्तं तेद्यापि त्यजति न मृगगव्याधर्भसः स्वलावण्या शंसादृतधनुषमनाय तृणवत् पुरः प्लोष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटना दवेति त्वामद्धावत वरदमुग्धा युवतय श्मशाने श्वा क्रीडा स्मरहरपिशाच सहचरा चिताभस्मालेपसृगपि नृकरोटी परिकर अमङ्गल्यं शीलं तव भवतु नामेवमखिलम् तथापि स्मर त्रीणां वरद परमं मङ्गलमसि मनः प्रत्यक्चित्ते सविदमविधायातमरुतः प्रहृष्य द्रोमाण प्रमदसलिलोत्सङ्गितदृश यदा लोक्याह्लादं हृदैव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत् किल भवाम् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुदरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरम् न वेद्मस्तत्तत्त्वं वयमिहतो यत्त्वं न भवसि त्रयीं तेस्रो वृत्रे स्त्रिभुवनमथो त्रीणपि सुरा नकाराद्यैर्वर्णे स्त्रिभिरभिदधत्तेण विकृति तुरीयं ते धामध्वनिभिर्वरुन्दानमडुभिः समस्तं व्यस्तं त्वां शरणद गृह्णात्योमिति पदम् भवः सर्वो रुद्रः पशुपतिरथो ग्रहसमान् तथा भीमेशानाविति यदभिधानाष्टकमिदम् अमोऽस्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणीत नमस्योऽस्मि भवते नमो निदिष्ठाय प्रियदवदवेष्ठाय च नमः नमः क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षेष्ठाय त्रियनयनयवेष्ठाय च नमः नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसि तदे सत्सङ्गारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तो मृडाय नमो नमः प्रमहसि पदे निस्त्रे गुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवस्यं क्वचेदं क्वच तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इतचकितममन्ये कृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्ज्वलं सिन्धुपात्रे सुरतरुवरशाखालेखनी पत्रमुर्वी
लिखति अधिगृहीत्वा शारदा सर्वकाल तदपि तव गुणानामीश पारं न याति। असुर सुर मुनीन्द्रैरर्चितस्येन्दुमौले ग्रथित गुण महिम्नो निर्गुणस्येश्वरस्य सकल गुण वरिष्ठ पुष्पदंता विदानो रुचिर्मलगुवृत्यैः स्तोत्रमेतच्चकार अहर हर नवद्यं धूर्जटेः स्तोत्रमेतत् पठति परम भक्त्या शुद्ध चित्त पुमान्य स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायो पुत्रवान् कीर्तिमाश्च महेशान्नापरो देवो महिम्नो नापरास्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरो परम् दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीं कुसुमदर्शननामा सर्वगन्धर्वराजः शशिधरवरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तमनमिदमकार्षीत् दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति अधिमनुष्यः प्राञ्जलिन्नान्यचेताः व्रजति शिवसमीपं किन्नरैः स्तूयमान स्तमनमिदममोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनोपम्य मनोहारि सर्वमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदाशिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते। श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किलबिषहरेण हर प्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेश। ॐ जय जय श्रीपुष्पदन्तविरचितं शिवमहिम्नस्तोत्रं श्रीशिवशिवार्पणमस्तु। श्रीपुष्पदन्त उवाच महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तद्वसन्नास्त्वयि गिरः अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन् ममापेश स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोः तद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोताभ्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्पेता वाचः परममममृतं निर्मितवत स्तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणी गुणकथनपुण्येन भवतः
पुनामित्यर्थेऽस्मिन् पुरमथन बोधिर्व्यवसिता तवेश्वर्यं यत् जगदुदय रक्षा प्रलयकृत् त्रयी वस्तुभ्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणिम् विहन्तुं व्याक्रोशिं द्विदधत इहैके जडधियः किमिह किं कायः सखलु किमुपाय स्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अत कैर्श्वर्ये त्वय्यनवसरदोस्तो हत धियः कुतर्कोऽयं काचिन्मुखरयति मोहाय जगतः अजन्मानो लोकः किमवयवन्तोऽपि जगता मधेष्ठातारं किं भवविधिर्नादृत्य भवति अनीशो वा कुर्याद्भुवनजनने कः परिकरो यतो मन्दास्त्वा प्रत्यमरवरशंसेरत इमे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रिजुकुटिलनापथजुषाम् नृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्ष खड्वाङ्गं परशुरजिनं भस्म फणिनः कपालं चेति यत्तव वरदतन्त्रोपकरणं सुरास्तां तां वृद्धिं दधति तु भवद्ब्रूप्रणीताम् नहि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो द्रोव्याद्रोव्ये जगति गदतेऽप्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवन् जिह्णेमि त्वां न खलु ननु दृष्टा मृक्मुखरता तवेश्वर्यं यत्नाद्यदुपरि विरिञ्चिर्हरिरदः परेच्छेतुं यात वनलमिनलस्कन्धवपुषः ततो भक्ते श्रद्धा भरगुरुगृणद्भ्यां गिरिशय स्वयं तस्ते ताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादासाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहून्नभृतरणकण्डोपरवशान् शिरः पद्मक्षीणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्ते स्त्रिपुरहरवे स्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्यापातालेऽप्यलसचलिताङ्गोष्ठशिरसि प्रतिष्ठा त्वय्यासे ध्रुवमुपचितो मुह्यति खल यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सति अधश्चक्रे बाणः परिजनविधेय त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसि तरि त्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसस्त्वयि यवनति अकाण्ड ब्रह्माण्ड क्षयचकित देवासुरकृपा
विधेयस्यासीद्यस्त्रीनयन विषं संहृतवता सकल्माषः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गाभ्यसनिना असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखा स पश्य निषत्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वशेषुपत्य परिभुव महीपादाघाताद्व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्यद्भुजपरिगरोग्णग्रहणम् मुहूर्द्योर्द्योस्त्यं यात्यनिवृत्तजटाताडितटता जगद्रक्षायै त्वं नटसि ननु वामेव विभूता वियद्व्यापि तारागणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्य प्रेषतलघुदृष्टशिरसि ते जगद्वीपाकारं जलदिवलयं तेन कृतमी त्यनेनैवो नेयं धृतमहिमदिव्यं तव वपुः रथक्षोणीयन्ता शतधृतिरगेन्द्रोधनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणीशर इति दिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधि विधैर्यैः क्रीडन्त्यो न खलु परतन्त्राः प्रभुदिय हरेस्ते साहस्रं कमलबलिमादाय पदयोः यदेको ने तस्मिन् निजमुदहरन्नेत्रकमलम् गतो भक्त्योद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां क्रतो सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रद्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्म सुजनः क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृता ऋषीणामार्वेज्यं शरणदसदस्याः सुरगणाः क्रतुर्भ्रंशस्त्वत्तः क्रतुफलविदानव्यसनिनः ध्रुवं कर्तुः श्रद्धा विदुरमभिचाराय हि मखः प्रजानाथं नाथ प्रसवमभिकं स्वां दुहितरं गतं रोहितभूतामृरमयिषु मृष्यस्य वपुषा धनुष्पाणेर्यार्तं देवमपि सपत्राकृतममुम् प्रसन्तं तेद्यापि त्यजति न मृगगव्याधरभसः स्वलावण्या शंसादृतधनुषमनाय तृणवत् पुरः प्लोष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटना दवेति त्वामद्धा बत वरदमुग्धा युवतय श्मशानेष्वा क्रीडा स्मरहरपिशा च सहचरा चिताभस्मालेपसृगपि नृकरोटी परिकर अमङ्गल्यं शीलं तव भवतु नामेवमखिलम्
तथापि स्मरत्रीणां वरद परमं मङ्गलमसि मनः प्रत्यक्चेत्ते सविदममिदायातमरुतः प्रहृष्य द्रोमाण प्रमदसलिलोत्सङ्गितदृशः यदा लोक्याह्लादं हृदैव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत् किल भवाम् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुदरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न वेद्मस्तत्तत्त्वं वयमिहतो यत्त्वं न भवसि त्रयीं तेस्रो वृत्रे स्त्रिभुवनमथो त्रीनपि सुरा नकाराद्यैर्वर्णे स्त्रिभिरभिदधत्तेण विकृति तुरीयं ते धामध्वनिभिर्वरुन्दानमडुभिः समस्तं व्यस्तं त्वां शरणद गृह्णात्योमिति पदम् भवः सर्वो रुद्रः पशुपतिरथो ग्रहसमान् तथा भीमेशानाविति यदभिधानाष्टकमिदम् अमोऽस्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणीत नमस्योऽस्मि भवते नमो निदेष्टाय प्रियदवदवेष्टाय च नमः नमः क्षोदिष्टाय स्मरहरमहिष्टाय च नमः नमो वर्षेष्ठाय त्रियनयनयवेष्टाय च नमः नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तो भवाय नमो नमः प्रबलतमसि तदे सत्सङ्गारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तो मृडाय नमो नमः प्रमहसि पदे निस्त्रे गुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेद क्व च तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इत चकितममन्दे कृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्ज्वलं सिन्धुपात्रे सुरतरुवरशाखालेखनी पत्रमुरुवि लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौले ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानो रुचिर्मलगुवृत्यैः स्तोत्रमेतच्चकार अहर हर नवद्यं धूर्जटेः स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायोः पुत्रवान् कीर्तिमाश्च महेशान्नापरो देवो महिम्नो नापरास्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोपरं दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीं कुसुमदर्शननामा सर्वगन्धर्वराजः
शशिधरवर मोलेर देव देवस्य दास सकलु निज महिमनो भ्रष्ट एवास्य रोषात् स्तमनमिदमकार्षी दिव्य दिव्यं महिम्नः सुरवर मुनि पूज्यं स्वर्ग मोक्षैक हेतुं पठति यदि मनुष्यः प्राञ्जलिन्नान्यचेताः व्रजति शिव समीपं किन्नरैः स्तूयमान स्तमनमिदमोघं पुष्पदन्त प्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनोपम्य मनोहारी सर्वमीश्वर वर्णनम् इत्येषा वाङ्मयी पूजा श्रीमत्शङ्कर पादयोः अर्पिता तेन देवेशः प्रीयतां मे सदाशिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किलबिषहरेण हर प्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेश ॐ जय जय श्रीपुष्पदन्तविरचितं शिवमहिम्नस्तोत्रं श्रीशिवशिवार्पणमस्तु श्रीपुष्पदन्त उवाच महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तद्वसन्नास्त्वयि गिरः अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन् ममापेश स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयो तद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोताभ्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्पेता वाचः परममृतं निर्मितवत स्तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणी गुणकथन पुण्येन भवतः पुनामित्यर्थेऽस्मिन् पुरमथन बोधिरव्यवसिता तवेश्वर्यं यत् जगदुदय रक्षा प्रलयकृत् त्रयी वस्तुभ्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणिं विहन्तुं व्याक्रोशिं द्विदधत इहैके जडधियः किमिह किं कायः सखलु किमुपाय स्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अत कैर्श्वर्ये त्वय्यनवसरदोस्तोहत धियः कुतर्कोऽयं काचिन्मुखरयति मोहाय जगतः अजन्मानो लोकः किमवयवन्तोऽपि जगता मधेष्ठातारं किं भवविधिर्नादृत्य भवति अनीशो वा कुर्याद्भुवनजननेकः परिकरो
यतो मन्दास्त्वाप्रत्यमरवर संशेरत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रिजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामण्डव इव महोक्ष खड्वाङ्गं परशुरजिनं भस्मपणिना कपालं चेति यत्तव वरदतन्त्रोपकरणम् सुरास्तां तां रेद्धिं दधति तु भवद्ब्रूप्रणीतां नहि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो द्रोप्याद्रोप्ये जगति गदतेऽप्यस्तभिषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवन् जिह्णेमि त्वां न खलु ननु दृष्टा मृक्मुखरता तवैश्वर्यं यत्नाद्यदुपरि विरञ्चिर्हरिरदः परेच्छेतुं यात वनलमिनलस्कन्धवपुषः ततो भक्ते श्रद्धा भरगुरुगृणद्भ्यां गिरिशय स्वयं तस्ते ताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादासाद्य त्रिभुवनमवैरभ्यतिकरं दशास्यो यद्बाहून भृतरणकण्डोपरवशान् शिरः पद्मक्षीणीरचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते स्त्रिपुरहरवे स्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्यापातालेऽप्यलसचलिताङ्गोष्ठशिरसि प्रतिष्ठा त्वय्यासे ध्रुवमुपचितो मुह्यति खल यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सति अधश्चक्रे बाणः परिजनविधेय त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसि तरि त्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसस्त्वयि यवनति अकाण्ड ब्रह्माण्ड क्षयचकित देवासुरकृपा विधेयस्यासीद्य स्त्रीनयन विषं संहृतवतः सकल्माषः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गाभ्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखा सपश्य निशत्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वशेषुपत्य परिभुव महीपादाघाताद्व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्यद्भुजपरिघरोग्णग्रहणम् मुहूर्त्योर्द्योस्त्यं यात्यनिभृतजटाताडितटता जगद्रक्षायै त्वं नटसि ननु वामेव विभुता वियद्व्यापि तारागणगुणितफेनोद्गमरुचिः
प्रवाहो वाराम्य प्रेषतलगोदृष्ट शिरसि ते जगद्वीपाकारं जलदिवलयं तेन कृतमी त्यनेन एवो नेयं धृतमहिमदेव्यं तव वपुः रथक्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणे शर इति दिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधि विधैर्यैः क्रीडन्त्यो न खलु परतन्त्रा प्रभुदिय हरेस्ते साहस्रं कमलबलिमाधाय पदयोः यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलम् गतो भक्त्योद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां क्रतो सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रद्वस्तं फलति पुरुषाराधनमृते अत स्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतो श्रद्धां बद्ध्वा दृढपरिकरः कर्म सुजनः क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृता ऋषीणामार्वेज्यं शरणद सदस्या सुरगणाः क्रतुर्भ्रंशस्त्वत्तः क्रतुफलवेदानव्यसनिनः ध्रुवं करतु श्रद्धा विदुरमभिचाराय हिमखः प्रजानाथं नाथ प्रसवममेकं स्वां दुहितरं गतं रोहितभूतामृरमयिषु मृष्यस्य वपुषा धनुष्पाणेर्यार्तं देवमपि सपत्राकृतममुम् त्रसन्तं तेद्यापि त्यजति न मृगगव्याधरभसः स्वलावण्या शंसादृतधनुषमनाय तृणवत् पुरः प्लोष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटना दवेति त्वामद्धा बत वरदमुग्धा युवतय श्मशाने श्वा क्रीडा स्मरहरपिशाच सहचरा चिताभस्मालेपसृगपि नृकरोटी परिकरः अमङ्गल्यं शीलं तव भवतु नामेवमखिलम् तथापि स्मर त्रीणां वरद परमं मङ्गलमसि मनः प्रत्यक्चित्ते सविदमविधायात्मरुतः प्रहृष्य द्रोमाण प्रमदसलिलोत्सङ्गितदृशः यदा लोक्याह्लादं हृदैव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत्किल भवां त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुदरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरम् न वेद्मस्तत्तत्त्वं वयमिहतो यत्त्वं न भवसि त्रयीन्तेऽस्रो वृत्रे स्त्रिभुवनमथो त्रीणपि सुरा नकाराद्यैर्वणे स्त्रिभिरभिदधत्तेण विकृति तुरीयं ते धामध्वनिभिर्वरुन्दानमडुभिः
समस्तं व्यस्तं त्वां शरणद गृह्णात्यो मिति पदम् भवः सर्वो रुद्रः पशुपतिरथो ग्रहसमान् तथा भीमेशानाविति यदभिधानाष्टकमिदम् अमोऽस्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणीत नमस्योऽस्मि भवते नमो निदेष्टाय प्रियदवदवेष्टाय च नमः नमः क्षोदिष्टाय स्मरहरमहिष्टाय च नमः नमो वर्षेष्ठाय त्रियनयनयवेष्टाय च नमः नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तो भवाय नमो नमः प्रबलतमसि तदे सत्सङ्गारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तो मृडाय नमो नमः प्रमहसि पदे निस्त्रे गुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेदम् क्वच तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इत चकितममन्दे कृत्य मा भक्तिराधा वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्ज्वलं सिन्धुपात्रे सुरतरुवरशाखालेखनी पत्रमुरुवि लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौले ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानो रुचिर्मलगुवृत्यैः स्तोत्रमेतच्चकार अहर हर नवद्यं धूर्जटेः स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायोः पुत्रवान् कीर्तिमाश्च महेशान्नापरो देवो महिम्नो नापरास्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरो परं दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीं कुसुमदर्शननामा सर्वगन्धर्वराजः शशिधरवरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तमनमिदमकार्षीत् दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुम् पठति यदि मनुष्यः प्राञ्जलिन्नान्यचेताः व्रजति शिवसमीपं किन्नरैः स्तूयमान स्तवनमिदमोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनोपम्य मनोहारि सर्वमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयतां मे सदाशिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा
त्रिकालं यः पठे नरः सर्व पाप विनिर्मुक्तः शिवलोके महीयते। श्री पुष्पदन्तमुख पंकज निर्गतेन स्तोत्रेण किलबिषहरेण हर प्रियेण कंठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेश। ओम जय जय श्री पुष्पदंत विरचितम् शिव महिम्न स्तोत्रम् श्री शिव शिवार्पणमस्तु।